CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 40 त्रयोदशः पाठः। सङ्ख्यागणना ननु सरला। अस्मिन् पृष्ठे बहूनि चित्राणि सन्ति। प्रथमं चित्रं कक्षायाः अस्ति। कक्षायाम् एकः शिक्षकः छात्रान् अवबोधयति। छात्राः च उत्तराणि प्रददन्ति। छात्राः: अत्र कक्षायां भवन्तः कति जनाः सन्ति? बालिका: सुमितः, विश्वनाथः, वीणा, उदिता, कमला, प्रीतिः, निरुपमा, प्रशान्तः, देवेशः, अहं च स्मः। अत्र चित्रे शिक्षकः बालिकां किञ्चित् पृच्छति। बालिका च उत्तरं ददाति। तर्हि कति छात्राः सन्ति? गणयतु। एकम् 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 एकम्। अपरस्मिन् चित्रे शिक्षकः बालिकां किञ्चित् वदति। अहो, भवन्तः संस्कृतेन गणनां न जानन्ति। अस्तु, अधुना सङ्ख्यागणनां पठामः। अहम् एकं सुन्दरं सङ्ख्यागीतं गायामि। भवन्तः अनुगायन्तु। पृष्ठसङ्ख्या 41 एकः सूर्यः चन्द्रोऽप्येकः मानवकुलमप्येकं द्वे नयने ननु जीवनि सकले प्रभवति सर्वो द्रष्टुम्। अस्मिन् पृष्ठे बहूनि चित्राणि सन्ति। एकत्र सूर्यस्य चित्रमस्ति, अपरत्र नेत्रयोः चित्रमस्ति, एकत्र ब्रह्मणः चित्रमस्ति, अपरत्र शिवस्य चित्रमस्ति, एकत्र हस्तस्य चित्रमस्ति, रिपीट्, अपरत्र देवस्य चित्रमस्ति, एकत्र दिनदर्शकस्य कैलेण्डर् इति चित्रमस्ति, अपरत्र गायकस्य चित्रमस्ति। एकः सूर्यः चन्द्रोऽप्येकः मानवकुलमप्येकं द्वे नयने ननु जीवनि सकले प्रभवति सर्वो द्रष्टुं लोकशङ्करस्त्रिनयनमूर्तिः नमाम्यहं तं प्रतिदिवसं चतुर्मुखोऽयं जगतः स्रष्टा तेन हि सृष्टं जीवकुलं पञ्चाङ्गुलयो मम करकमले लोको विदधति गणनां सुरसेनानिः षण्मुखदेवः सततं पातेयम् अमरगणम्। सप्तवासरः सप्ताहे ननु स्वरः सुमधुरः सप्त ऊर्ध्वम् अधस्तात् लोकः सप्त ख्याता ऋषयः सप्त। पृष्ठसङ्ख्या 42 अस्मिन् पृष्ठे त्रीणि चित्राणि सन्ति। प्रथमे चित्रे एकः बालकः सूर्यसम्मुखं तिष्ठति। सः हस्तमाध्यमेन दिशं दर्शयति। ऊर्ध्वम्, अधः, पूर्वदिशा, आग्नेयदिशा, दक्षिणदिशा, नैऋत्यदिशा, पश्चिमदिशा, वायव्यदिशा, उत्तरदिशा, ईशानदिशा। अपरं चित्रं सौरमण्डलस्य अस्ति। सौरमण्डले बहवः ग्रहाः सन्ति। अष्टदिग्गजा धरन्ति धरणीम् उपकृतिशीला अतुलबलाः नवग्रहा ननु विपुले गगने चरन्ति सततं नियततया। अत्र एकं चित्रमस्ति। चित्रे द्वौ बालकौ स्तः। तयोः हस्ते एकं स्फोरकपत्रमस्ति। पूर्वाद्या 10 दिशः प्रसिद्धाः। सङ्ख्यागणना ननु सरला। गायामो वयममितामोदं कुर्मो बहुधा करतालम्। लेखकः डॉक्टर जनार्दन हेगडे। एकं स्फोरकपत्रमस्ति। स्फोरकपत्रे लिखितमस्ति गृहस्य 10 दिशाः: पूर्वदिशा, पश्चिमदिशा, उत्तरदिशा, दक्षिणदिशा, ईशानदिशा, आग्नेयदिशा, नैऋत्यदिशा, वायव्यदिशा, ऊर्ध्वम्, अधः।
वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। जीविनी जीवे प्राणी में इन द लिविंग बीइंग रिक्तस्थानम स्रष्टा सृष्टिकर्ता ब्रह्मा सृष्टिकर्ता ब्रह्मा क्रिएटर ऑफ यूनिवर्स रिक्तस्थानम करकमले हस्तारविंदे कमल जैसे हाथ में इन द लोटस लाइक हैंड रिक्तस्थानम विदधति कुर्वन्ति करते हैं आर डूइंग रिक्तस्थानम गणनाम गणनम गिनती काउंटिंग रिक्तस्थानम सुरसेनानी कार्तिकेयः देवों के सेनापति कार्तिकेय कमांडर इन चीफ ऑफ गॉड्स रिक्तस्थानम पाति रक्षति रक्षा करता है प्रोटेक्ट्स रिक्तस्थानम सप्ताहे दिवस सप्तके सप्ताह में इन अ वीक रिक्तस्थानम पृष्ठ संख्या 43 तालिका शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। ऋषयः मुनयः ऋषिगण सेजेस रिक्तस्थानम ऊर्ध्वम उपरि ऊपर अबव रिक्तस्थानम अधः निम्नभागे नीचे बिलो रिक्तस्थानम उपकृतिशीलाः उपकार स्वभावाः उपकार स्वभाव वाले दोज हु आर ऑफ हेल्पफुल नेचर रिक्तस्थानम अतुल बलाः अतुल्य शक्ति संपन्नाः अतुलनीय बल वाले एक्स्ट्रा ऑर्डिनरीली स्ट्रॉन्ग रिक्तस्थानम नियततया नियमित रूपेण नियमित रूप से कंटिन्यूअसली रिक्तस्थानम दिशः दिशाः दिशाएं डायरेक्शंस रिक्तस्थानम अमितामोदम अत्यानंदपूर्वकम अति आनंदपूर्वक विद ग्रेट ऑब्लिक लिमिटलेस डिलाइट रिक्तस्थानम करतालम करतलध्वनिः ताली क्लैप रिक्तस्थानम रिक्तस्थानानि आत्मना पूरणीयानि वयं संख्यां गणयामः 1-50 पर्यन्तम् 1 एकं 2 द्वे 3 त्रीणि 4 चत्वारि 5 पञ्च 6 षट् 7 सप्त 8 अष्ट 9 नव 10 दश 11 एकादश 12 द्वादश 13 त्रयोदश 14 चतुर्दश 15 पञ्चदश 16 षोडश 17 सप्तदश 18 अष्टादश 19 नवदश 20 विंशतिः 21 एकविंशतिः 22 द्वाविंशतिः 23 त्रयोविंशतिः 24 चतुर्विंशतिः 25 पंचविंशतिः 26 षड्विंशतिः 27 सप्तविंशतिः 28 अष्टाविंशतिः 29 नवविंशतिः 30 त्रिंशत् 31 एकत्रिंशत् 32 द्वात्रिंशत् 33 त्रयस्त्रिंशत् 34 चतुस्त्रिंशत् 35 पंचत्रिंशत् 36 षट्त्रिंशत् 37 सप्तत्रिंशत् 38 अष्टात्रिंशत् 39 नवत्रिंशत् 40 चत्वारिंशत् 41 एकचत्वारिंशत् 42 द्विचत्वारिंशत् 43 त्रिचत्वारिंशत् 44 चतुश्चत्वारिंशत् 45 पञ्चचत्वारिंशत् 46 षट्चत्वारिंशत् 47 सप्तचत्वारिंशत् 48 अष्टचत्वारिंशत् 49 नवचत्वारिंशत्
50 50। पृष्ठ संख्या 44 वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1 पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् एकपदेन उत्तराणि लिखन्तु। क कः एकः अस्ति? ख कः षण्मुखदेवः अस्ति? ग कः त्रिनयनमूर्तिः अस्ति? घ का सरला अस्ति? ङ के अतुलबलाः सन्ति? प्रश्न संख्या 2 उदाहरणानुगुणं शब्दानां पुरतः उचितां संख्यां लिखन्तु। यथा आकाशे रिक्तस्थानं सूर्यः विभाति कोष्ठकम् 1 2 3 4। उदाहरणम् आकाशे 1 सूर्यः विभाति। क मम हस्ते रिक्तस्थानम् अङ्गुलयः सन्ति कोष्ठकम् 9 5 8 7। ख सप्ताहे रिक्तस्थानं वासराः भवन्ति कोष्ठकम् 6 10 7 5। ग कार्तिकेयस्य रिक्तस्थानं मुखानि सन्ति कोष्ठकम् 1 6 10 3। घ व्याकरणे रिक्तस्थानं वचनानि सन्ति कोष्ठकम् 10 9 3 5। ङ गगने रिक्तस्थानं ग्रहाः सन्ति कोष्ठकम् 8 7 9 10। प्रश्न संख्या 3 उदाहरणानुसारं संख्यां संख्यापदं च लिखन्तु। यथा भवतः परिवारे कति जनाः सन्ति? उदाहरणं 5 कोष्ठकं 5। क कति दिशः सन्ति? रिक्तस्थानं कोष्ठकं रिक्तस्थानं। ख सप्ताहे कति वासराः भवन्ति? रिक्तस्थानं कोष्ठकं रिक्तस्थानं। ग वर्षे कति मासाः भवन्ति? रिक्तस्थानं कोष्ठकं रिक्तस्थानं। घ भवतः कति दन्ताः सन्ति? रिक्तस्थानं कोष्ठकं रिक्तस्थानं। ङ स्वराः कति भवन्ति? रिक्तस्थानं कोष्ठकं रिक्तस्थानं। पृष्ठ संख्या 45 प्रश्न संख्या 4 अधः प्रदत्तेन पदेन सह संख्यां योजयन्तु। तालिका अ क 5 ख 1 ग 8 घ 20 ङ 13। तालिका ब 20 13 5 1 8। प्रश्न संख्या 5 उपस्थिति पत्रं पश्यन्तु संख्यां वदन्तु लिखन्तु च। तालिका उपस्थिति क्रम संख्या नाम 1 1 गणेशः 2 2 गीताञ्जलिः 3 त्रीणि जगन्नाथः 4 4 दिनेशः 5 5 प्रज्ञा 6 6 बलरामः 7 7 मोहनः 8 8 राधिका 9 9 सुभद्रा 10 10 स्वयंप्रभा। क गणेशस्य उपस्थिति संख्या का? रिक्तस्थानं। ख सुभद्रायाः रिपीट सुभद्रायाः उपस्थिति संख्या का? रिक्तस्थानं। ग स्वयंप्रभायाः उपस्थिति संख्या का? रिक्तस्थानं। घ जगन्नाथस्य उपस्थिति संख्या का? रिक्तस्थानं। ङ गणेशस्य उपस्थिति संख्या का? रिक्तस्थानं। पृष्ठ संख्या 46 प्रश्न संख्या 6 चित्रं पश्यन्तु संख्याः वदन्तु द्वितीये चित्रे अंकैः च ताः संख्याः लिखन्तु। चित्रे अष्टगोलकाः सन्ति। अत्र लिखितमस्ति 5 4 8 14 50 16 22 केन्द्रभागे 3। अपरस्मिन् चित्रे रिक्तगोलकाः सन्ति। रिक्तगोलकाः पूरणीयाः। प्रश्न संख्या 7 चित्रं पश्यन्तु संख्याः वदन्तु
द्वितीये चित्रे शब्दैः च ताः संख्याः लिखन्तु। एकस्मिन् चित्रे सप्तगोलकाः सन्ति। अत्र लिखितमस्ति 36, 11, 17, 9, 14, 20, 25 इति संख्याः। अपरस्मिन् चित्रे रिक्तगोलकाः सन्ति। रिक्तगोलकेषु शब्दैः संख्यां लिखन्तु। पृष्ठसंख्या 47उत्तरशतम्। योग्यता विस्तरः। संख्या प्रसिद्धिः 1, 1 ब्रह्म, 2, 2 अयने, उत्तरायणं दक्षिणायनं, 3, 3 वचनानि, एकवचनं, द्विवचनं, बहुवचनं, 4, 4 युगानि, कृतयुगं, त्रेतायुगं, द्वापरयुगं, कलियुगं, 5, 5 अङ्गानि, तिथिः, वासरः, नक्षत्रं, योगः, करणं, 6, 6 रसाः, मधुरः, अम्लः, लवणः, कटुः, तिक्तः, कषायः, 7, 7 ऋषयः, मरीचिः, अत्रिः, अंगिरा, पुलस्त्य, पुलः, क्रतुः, वसिष्ठः, 8, 8 दिक्पालाः, इन्द्रः, अग्निः, यमः, निरतिः, वरुणः, वायुः, कुबेरः, ईशानः, 9, नवग्रहाः, सूर्यः, चन्द्रः, मङ्गलः, बुधः, गुरुः, शुक्रः, शनिः, राहुः, केतुः, 10, 10 दिशाः, पूर्वदिशा, पश्चिमदिशा, उत्तरदिशा, दक्षिणदिशा, आग्नेयकोणः, नैऋत्यकोणः, वायव्यकोणः, ईशानकोणः, ऊर्ध्वम्, अधः। गतिविधिकार्यम्। अत्रेकं चित्रमस्ति। चित्रे माता पाकशालायाम् अस्ति। सा जलेन, निम्बूफलकेन च शीतपेयं निर्माति। तस्याः समक्षम् एका लघ्वी बालिका अस्ति। तस्याः हस्ते एकः चषकः अस्ति। संख्यागीतम्। 1, 2, 1, 2 पश्यत किमस्ति मम हस्ते। 3, 4, 3, 4 हस्ते पात्रं पात्रे वारि। 5, 6, 5, 6 जम्बीररसं योजयत। 7, 8, 7, 8 लवणं गुणं च मेलयत। 9, 10, 9, 10 शनैः शनैः मन्थयत। पृष्ठसंख्या 48उत्तरशतम्। परियोजनाकार्यम्। चित्रे रिक्तस्थलेषु अंकैः संख्यां लिखन्तु। रिपीट। पृष्ठसंख्या 48उत्तरशतम्। परियोजनाकार्यम्। चित्रे रिक्तस्थलेषु अंकैः संख्यां लिखन्तु। अस्मिन् पृष्ठे लूडो क्रीडामार्गे कतिपयाः संख्याः लिखिताः सन्ति, यथा 1, 9, 14, 22, 27, 35, 40, 48, 51, 52। संख्यानामानि संस्कृते लिखन्तु। 13 पाठः समाप्तः। शृण्वन्तः आसन् षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी। ध्वन्याङ्कनं मंजू कुमारी। निर्माणसहयोगः कुसुमलता। निर्देशनम् एवं निर्माणं विमलेश चौधरी। एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।